शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तम् उपास्महे। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ श्रीमहागणपतिसहस्रनामस्तोत्रम्। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोदामोदः सुरानन्दो मदोत्कटः हेरम्ब शम्बर शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भेरुर्मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शालकः संमितोमितः कूष्माण्डसामसम्भूते दुर्जयो जयः भूपते भुवनपते भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिगृणिः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपते प्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहते ध्वस्तसिन्धुसलिलपोषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डली हारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सत्यो जातस्वर्णमुञ्ज मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदसनो फालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजे देवदेवः स्मरप्राण दीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भो
जन्मलयोन्मेष निमेषोऽज्ञर्कसोमदृक् गिरीन्द्रैकरदो धर्माधर्मोष्ठ सामबृंहितः ग्रहशदसनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामतोत्कटः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः पृथ्वीकटिस्पष्टिलिङ्गः शैलोरुत्तस्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारेणिवारितः प्रतापे कस्य पसुतो गणपोविष्टपे बली यशस्वी धार्मिकस्वोजाः प्रथमः प्रथमेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदोज्ज्वालिनीमौलिलालितः नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः सकामदायिनीपीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यानित्यावतंसितः सविघ्ननाशिनीपीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्फ संवृत्तपाष्णिकः पीनजङ्घश्लिष्टजानुः स्थूलोरुप्रोन्नमत्कटिः निम्ननाभिः स्थूलकुक्षि पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गसंयदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटे सूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरविजितः सर्वावयवः सम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदैककरः शाङ्घी बीजापूरी गदाधरः इक्षुचापधरः शूलीचक्रपाणि सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी
रुद्राक्षमालाधरो ज्ञानमुद्रावान्मुक्तरायुधः पूर्णपात्रे कम्बुधरो विधृताली समुद्गकः मातुलुङ्गधरश्चोतकलिकाभृत्कुठारवान् पुष्करस्थः स्वर्णघटे पूर्णरत्नाभिवर्षकः भारते सुन्दरे नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः समेधितः समृद्धः श्रीरुद्धिः सिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृत्तदौर्मुख्यदुर्मुखः विघ्नसम्पल्लवोपघ्न सेवो निद्रमदद्रवः विघ्नगृह्निघ्नचरणो द्राविणी शक्ति सत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्र श्रीरधिष्ठित वसुन्धरः वसुन्धरामदोन्नद्ध महाशङ्खनिधिप्रभुः नमद्वसुमती मौलिमहापद्मनिधिप्रभुः सर्वसद्गुरु संसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखापवननन्दनः अग्रप्रत्यग्रनयनो देव्यास्त्राणां प्रयोगवित् ऐरावतादिसर्वासा वारणावरणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावहः अजिताच्युतपादाब्जो नित्यानित्यावतंसितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी कामनः काममालिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो पुंबीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिरथो ह्यच्युतोऽमृतमक्षरम् अप्रतक्योक्षयो जयो नाधारो नामयो मलः अमोघसिद्धिरद्वैतामघोरो प्रमिताननः अनाकारोऽब्धिभूम्यग्नि बलज्ञो
इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्देवरदलश्यामः इन्दुमण्डलनिर्मलः इत्वप्रिया इडाभाग इडाधामेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत इतिह ईषणात्रयकल्पान्त इहामात्रविवर्जितः उपेन्द्र उडुभृन्मौलि रुण्डेरकरबलिप्रियः उन्नतानन उत्तुङ्गः उदारत्रिदशाग्रणीः ऊर्जस्वानोष्मलमद ऊहापोहदुरासदः ऋग्यजुःसामसम्भूतिर्वृद्धि सिद्धिप्रवर्तकः ऋजुच्चित्तैकसुलभः ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिस्सुरद्विषां लुप्तश्रीर्विमुखाचानां लूताविस्फोटनाशनः एकारपीठमध्यस्थः एकपादकृतासनः एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यमयः कामुष्मिकप्रदः ऐरम्मदसमोन्मेषः ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कार ओजस्वानौषधीपतिः औदार्यनिधिरौद्धत्य धौर्योन्नत्यनिस्वनः अङ्कुशस्सुरनागानामङ्कुशस्सुरविद्विषाम् असमस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलूधर कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कतकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गखातान्तस्थ खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरसुहृच्चण्डेशश्चण्डविक्रमः चराचरपतिश्चिन्तामणि चर्वणलालसः छन्दश्छन्दो वपुश्चन्दो दुर्लक्षश्छन्दविग्रहः जगद्योनिजगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलज्झलोल्लसत्तानझुङ्कारी भ्रमराकुलः टङ्कारस्फारसम्रावष्टङ्कारिमणिनूपुरः ठत्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो डाकिनी
दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणधारणः दंष्ट्रालज्ञद्विपघटो देवाद्धनृगजाकृतिः धनधान्यपतिधन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणताते निवारणः फलहस्तफणिपतिः भेत्कारः फाणितप्रियः बाणाचिताङ्घ्रियुगलो बालकेळिकुतूहले ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचेत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगतिर्मतिर्मत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणाचितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतो मुखः वामदेवो विश्वनेता वज्रनिवारणः विश्वबन्धन विष्कम्भाधारो विश्वेश्वरप्रभुः शब्दब्रह्म समप्राप्यः शम्भुशक्तिगणेश्वरः शब्दब्रह्म समप्राप्यः शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शिखरीश्वरः षड्ऋतुकुसुमस्रग्वेषडाधारः षडक्षरः संसारवैद्यः सर्वज्ञ सर्वभेषजभेषजं सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भः सदसद्व्यक्तिदायकः साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखे हंसो हस्ति पिशाचेशो हव
तस्य करो गर्भ दोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारे दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकाराकः लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परक्षणः घटे मुहूर्तं प्रहरो दिवानक्तमहर्निशम् पक्षो मासो यनं वर्षं युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारकरणमंसकम् लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जेवो बुधो भौम शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् भूरापोऽग्निर्मरुद्व्योमाहं कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिरो रुद्रः ईशः शक्तिः सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूत मनुष्या पशवः खगाः समुद्राः सरितः शैलाः भूतं भव्यं भवोद्भवः साङ्ख्यं पातं जलं योगः पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योग सत्यमणुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौषड्वौ षड्वषण्णमः ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः एक एकाक्षराधारः एकाक्षरपरायणः एकाग्रधीरेकवीरः एकानेकस्वरूपधृक् द्विरूपो द्विभुजोद्व्यक्षो विरदोद्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्थी भोजनप्रीतश्चतुर्थी तिथिः सम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृत् पञ्चाधार पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रिय पञ्चबाण पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः षडध्वत्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखभ्राता षट्
शक्ति परिवारितः षड्वैरिवर्गविध्वंसी षडूर्मी भयभञ्जनः षट्तर्कदूरः षट्कर्म निरत षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातॄनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तेध्येयमूर्तेरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनित्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथ महानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः एकादशादिभिरुद्रैस्तुत एकादशाक्षरः द्वादशोद्दण्डदोद्दण्डो द्वादशान्तनिकेतनः त्रयोदशाभिधा भिन्न विश्वे देवाधिदैवतं चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशादिवेद्याढ्यश्चतुर्दश जगत्प्रभुः सामपञ्चदशः पञ्चदशी सीतांशु निर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदशः सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः एकविंशः पुमानेकाविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेश सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः नवदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चादशदक्षरश्रेणी पञ्चाशत्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तिसः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरः संश्रयः चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी बृन्दवन्दिनी
अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतीक्ष्णः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणभृत्पणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहः संस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवाभव्याध्युष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्रह्मे मुहूर्ते वैय पठेत् प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संयमनं विश्वसंवादो वादपाटवं सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्वं च कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्याभिवृद्धिश्च सकृदस्य जपात् भवेत् वश्यं चतुर्विधं नृणां जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थं सदा सस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनं शाकिनी डाकिनी रक्षो यक्षो रगभयापहम् साम्राज्य सुखदं चैव समस्तरिपुमर्दनं समस्तकलहध्वंसी दिग्धबीजप्ररोहणं दुःखप्रशमनं क्रुद्धस्वामि चित्तप्रसादनं षट्कर्माष्टमहासिद्धित्रिकालज्ञानसाधनं परकृत्योपशमनं परचक्रविमर्दनं सङ्ग्रामरङ्गे सर्वेषामिदमेकं जयावहं सर्ववन्ध्यात्वदोषज्ञं गर्भरक्षैककारणं पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदं देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गृहं जहाति श्रीर्यत्रायं पठ्यते स्तवः क्षयकुष्ठप्रमेहार्मो भगन्धरविशोचिकाः गुल्मं प्लीहानमस्मानमतिसारं महोदरं कासं श्वासमुदावर्तं शूलशोकादिसम्भवं शिरोरोगं वमि
मिंहिकां गण्डमालामरोचकं वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगं दोषादिसम्भवं सर्वं प्रशमयत्यासस्तोत्रस्यास्य सकृज्जपात् सकृत्पाठेन संसिद्धिः स्त्रीसूत्रपतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये महागणपतिस्तोत्रं सकामः प्रजपन्निदम् इच्छितान् सकलान् भोगानुपभुज्येह पार्थिवान् मनोरथफलैर्देव्यै व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्रब्रह्म सर्वादिसद्मसु कामरूपः कामगतिः कामतो विचरन्निह भुक्त्वा यथेप्सितान् भोगानभीष्टान् सह बन्धुभिः गणेशानुचरो भूत्वा महागणपते प्रियः नन्दीश्वरादिसानन्दे नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्र निर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जाते स्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंस्थितः निरन्तरोदितानन्दे परमानन्दसंविदे विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः यो नामभिर्हुनेदेतैरर्चयेत् पूजयेन्नरः राजानो वश्यतां यान्ति रिपवो यान्ति दासतां मन्त्राः सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम नभस्ये मासे शुक्लायां चतुर्थ्यां मम जन्मनि दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण जुहुयात् भक्तिसंयुतः तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम् इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकं स्वच्छन्दचारिणाप्येष येनायं धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरध्युष्टकोटिभिः पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरं दानैरशेषैरखिलैर्वतैश्च तीर्थैरशेषैरखिलैर्मखैश्च न तत्फलं विन्दति यद्गणेश सहस्रनाम्नां स्मरणेन सद्यः एतन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोज्जिहाने सायं मध्यं दिने वा त्रिश्रवणमथवा सन्ततं वा जनो यः सस्यादैश्वर्यधुर्यः प्रभवति वचसां कीर्तिमुच्चैस्तनोति प्रत्योहं हन्ति विश्वं वसयति सुचिरं वर्धते पुत्रपौत्रैः अकिञ्चनोऽपि मत्प्राप्तिचिन्तको नियतासनः
जपेत्तु चतुरो मासाङ्गणेशार्चन तत्परः दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञा पारमेश्वरी आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चात्तदानाः कीर्तिर्नित्यावदाता भणितिरभिनवा कान्तिरव्याधिभव्या पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यदेतच्च सत्यं नित्यं यस्तोत्रमेतत्पठति गणपतेस्तस्य हस्ते समस्तम् गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्लक्षप्रदः क्षिप्रप्रसादनः अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशापूरको वरदः शिवः काश्यपो नन्दनो वाचा सिद्धो ढुण्ढिविनायकः मोदकैरेभिरत्रैकविंशत्यानामभिः पुमान् यस्तौते मद्गतमनाममाराधन तत्परः स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः नमो नमः सुरवरपूजिताङ्घ्रये नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलपदैकसिद्धये नमो नमः करिकलभाननायते किङ्किणीगणरणितस्तव चरणः प्रकटितगुरुमतिचरितविशेषः मदजललहरी कलितकपोलः शमयतु दुरितं गणपतिदेवः